జై శ్రీమన్నారాయణ. జై జై శ్రీమన్నారాయణ. ధనుర్మాసంలో భాగంగా శ్రీ వెంకటేశ్వర స్వామి దేవాలయంలో తిరుప్పవై సేవ నిర్వహిస్తున్న భక్తులు. తిరుప్పావైలో 24వ పాసురంలో గోదాదేవి రంగనాయక స్వాముల వారికి ముత్యాల హారతిని సమర్పిస్తారు. ఈ ముత్యాల హారతిని గోదాదేవి రంగనాయకుడికి సమర్పించినట్లుగా వెంకటేశ్వర స్వామి ఆలయాల్లో మహిళలు గోదాదేవిగా భావించుకుని రంగనాయకుడికి ముత్యాల హారతిని సమర్పిస్తారన్నమాట. ముత్యాల హారతి విధానం: వెండి పళ్ళెం, ఇత్తడి పళ్ళెం లేదా రాగి పళ్ళెంలో బియ్యం పిండితో 1 లేదా 3 లేదా 5 దీపాలను చేసుకుని ఈ దీపాన్ని వెండి లేదా రాగి పళ్ళాల్లో పెట్టుకుని ముత్యాలను, పువ్వులను అలంకరించి ఆ అలంకరించుకున్నటువంటి పళ్ళెంతో ఉన్నటువంటి హారతిని గోదా అమ్మవారికి సమర్పణ చేయడం జరుగుతుంది. तुलसी वनोद्भवे देवी गोदादेवी नमोस्तुते। संजाते कृष्ण भक्ति समुचिते पुष्पहारधरे देवी गोदादेवी नमोस्तुते। गोपी कन्या सहोल्लासे आचार्यान् भक्तिभाजिने विल्लिपुत्तूर्निवासस्ते गोदादेवी नमोस्तुते। रंगमंगलकरे देवी रंगनाथ हृदयस्थिते चूड़ीपुरप्रिये देवी गोदादेवी नमोस्तुते। संभूते तुलसी वन विहारिणे पुष्प संग्रह कैंकर्ये गोदादेवी नमोस्तुते। धनुर्मास व्रतानिष्ठे गोपी कन्या स्नेहकांक्षिणी श्री कृष्ण प्रियकरे देवी गोदादेवी नमोस्तुते। भूदेवी वंश संभूते भक्ताभीष्ट प्रदायिनी रामानुज सोदरी देवी गोदादेवी नमोस्तुते। आध्यात्माश्रिते देवी अष्टलक्ष्मी स्वरूपिणी अहंकारवर्जिते देवी गोदादेवी नमोस्तुते। नित्यस्थिते नित्यशुद्धे श्रीवर्गे मार्गदर्शिनी रंगमन्नारप्रिये देवी गोदादेवी नमोस्तुते। गोदाष्टकमिदं पुण्यं पठेत् भक्ति समन्वितः सर्वाभीष्टफलं सिद्ध्यं मोक्षसम्पदमुच्यते। मङ्गलं श्री गोदादेवीकी मङ्गलं श्रीरङ्गनाथुनिकी मङ्गलं भक्तवृन्दमुनकु मङ्गलं जय मङ्गलं शुभमङ्गलम्। वसुदेवसुतं देवं कंसचाणूरमर्दनं देवकी परमानन्दं कृष्णं वन्दे जगद्गुरुं। वसुदेवसुतं देवं कंसचाणूरमर्दनं देवकी परमानन्दं कृष्णं वन्दे जगद्गुरुं। संहारं विश्वशोभितं रत्नकङ्कणकेयूरं कृष्णं वन्दे जगद्गुरुं। विलालक संयुक्तं पूर्णचन्द्रनिवारणं विलसत्कुण्डलधरं देवं कृष्णं वन्दे जगद्गुरुं। मन्दारगन्ध संयुक्तं चारुहासं चतुर्भुजं वैरिविद्यावचूडाङ्गं कृष्णं वन्दे जगद्गुरुं। गोल्लपद्मपत्राक्षं नीलजीमूलसन्निभं व्याजवानां शिरोरत्नं कृष्णं वन्दे जगद्गुरुं। रुक्मिणीकेलि संयुक्तं पीताम्बरसुशोभितम् आवाप्ततुलसीगन्धं कृष्णं वन्दे जगद्गुरुं। गोपिकानां कुसद्वन्द्वा कुङ्कुमाङ्कितवक्षसं श्रीनिकेतमहेश्वासं कृष्णं वन्दे जगद्गुरुं। श्रीवत्साङ्गं मघोरस्कं वनमाला विराजितं शङ्खचक्रधरं देवं कृष्णं वन्दे जगद्गुरुं। श्रीवत्साङ्गं मघोरस्कं वनमाला विराजितं शङ्खचक्रधरं देवं कृष्णं वन्दे जगद्गुरुं। कृष्णाष्टकमिदं पुण्यं प्रातरुत्थाय प्रदे कोटिजन्मकृतं पापं स्मरणेन विनश्यति। या मात्रं दीपत्यादिज्ञानमं यतीन्द्रपरमं वन्दे रम्यजामातरं मुनिं। लक्ष्मीनाथसमारम्भां नाथयामुनमध्यमाम् अस्मदाचार्यपर्यन्तां वन्दे गुरुपरम्परां। यो नित्यमच्युतपदां भुजयुग्मरुक्मा व्यामोहतस्ततितराणि कृणाय मेने अस्मद्गुरो भगवतोऽस्य दैवसिंहो रामानुजस्य शरणं प्रपद्ये। मातापिता युवतया सनया विभूतिः सर्वं यदेव नियमेन मदन्वयानाम् आद्यस्य न कुलपते वक्राभिरामं श्रीमत्तरङ्गिपुरं प्रणमामि मूर्धा। भूतं धरत्वमहदाग्भयमट्टनादा श्रीमद्विशारकुलशेखरयोगिवाहान् भक्तान्विरेण परकालयतीन्द्रविश्रां श्रीमत्पराङ्कुशमुनिं प्रणतोऽसि नित्यम्। ॐ भगवन्नारायणाभिमतानुरूपस्वरूपरूपगणविभवा ऐश्वर्यशीलादि
सर्वनालयां भगवतीं प्रियं देवी नित्यानपायिनी शरण्यामनन्यशरणः शरणमहं प्रपद्ये देवदेव महादेवा त्रिकालज्ञमहेश्वरा अष्टोत्तरशतं लक्ष्म्याः शोधिमिच्छामि तत्त्वतः देवी साधु महाभागे महाभाग्यप्रदायकम् सर्वदारिद्र्यशमनं श्रवणात् भोक्तिमुक्तदम् दुर्लभं सर्वदेवानां विचिरस्तिकलास्पदम् नमस्तदेव संसेव्यं मणिमाद्यश्च सिद्धिदम् मम प्रीत्यर्घ भजामि समाहितमनः शृणु बीजपदमित्युक्तं जगतस्तु भुवनेश्वरी ध्यानं वन्दे पद्मकरां प्रसन्नवदनां सौभाग्यदां भाग्यदा अष्टाभीष्टफलप्रदा हरिहरब्रह्मादिभिस्सेविता जनयने सरोजहस्ते धवलतरां भुजगन्धमाल्यशोभे प्रकृतिं विद्यां सर्वभूतहितप्रदां वाचं पद्मालयां पद्मां शुचिस्वाहां स्वदां सुताम् अतिथिं च दिदीप्तां वसुधां वसुधारिणीम् अनुग्रहां प्रराकुतिं मनगामनिवल्लभाम् नमामि धर्मनिलयां करुणां लोकमातरम् पद्मोद्भवां पद्ममुखीं पद्मनाभप्रियां रमाम् पुण्यकन्दां सुप्रसन्नां प्रसादमुखीं रमाम् चतुर्भुजां चन्द्ररूपां इतिरामित्युशीतलाम् विमलां विश्वजनीं पुष्टिं दारिद्र्यनाशिनीं भास्करीं बिल्वनिलयां वरारोहामि शस्त्रीं धनधान्यकरीं सिद्धिं श्रौतसौम्यां शुभप्रदां उमां हिरण्यप्राकारां समुद्रतनयां प्रियां विष्णुवतीं प्रसन्नाक्षीं नारायणसमाश्रितां नवदुर्गा महाकाली ब्रह्मविष्णुवात्मिका लक्ष्मीं क्षीरसमुद्रराजतनयां श्रीरङ्गधामेश्वरी श्रीमन्मन्थकटाक्षलब्धविभवद्ब्रह्मेन्द्रगङ्गाधरा मातर्नमामि कमले कमलायताक्षी श्रीविष्णुर्कमलवासिनी विश्वमातः त्रिकालां योजयेद्विद्वां क्षिद्मानां विजितेन्द्रियः देवी नाम सहस्रेषु पुण्यमष्टोत्तरं शतम् तद्दीनान् पठेत् वत्सरमात्रकम् दारिद्र्यमोचनं नाम्ना स्तोत्रमम्बापरं शतम् उक्त्वा विपुलान् भोगानन्ते सायुज्यमाप्नुयात् देवी सर्वाभरणभूषितामधाय इति श्रीलक्ष्मीअष्टोत्तरशतनामावली सम्पूर्णः श्रीविष्णुसहस्रनामस्तोत्रप्रारम्भः शुक्लां भरधरं विष्णुं शशिवर्णं चतुर्भुजं यस्य जगद्वक्त्राण्याः वाणिसद्याः मनीषणम् व्यासं वसिष्ठनप्तारां सिद्धिं पौत्रमकल्मषम् व्यासाय विष्णुरूपाय व्यासरूपाय विष्णवे निकाराय शुद्धाय नित्याय परमात्मने
सर्वजिष्णवे यस्य स्मरणमात्रेण जन्म संसारबन्धना विमुच्यते नमस्तस्मै विष्णवे प्रभविष्णवे ॐ नमो विष्णवे प्रभविष्णवे वैशम्पायन उवाच कृत्वा धर्मेण शेषेण पावनानि च सर्वजः युधिष्ठिरोवाच किमेकं दैवतं लोके किं वाप्येकं परायणम् सुबन्धकमत्यन्तं प्राप्नुयोर्मानवाः शुभा धर्म सर्वधर्माणां भवतः परमो मतः किञ्जपन्मुच्यते जन्तुर्जन्म संसारबन्धनात् श्रीकृष्णोवाच जगत्प्रभुं देवदेवम् अनन्तं पुरुषोत्तमम् सुवर्णाम सहस्रेण पुरुषशतरोतिरः अनेव चाक्षिणा नित्यं भक्ता पुरुषमव्ययम् ध्यायन् सुवर्णमस्यञ्जायमानसमेव च अनादिनिधनं विष्णुं सर्वलोकमहेश्वरम् लोकाध्यक्षं सुवन्नित्यं सर्वदुःखादितो भवेत् ब्रह्मण्यं सर्वधर्मज्ञं लोकानां कीर्तिवर्धनम् लोकनाथमहद्भुतं सर्वभूतभवद्भवम् एष मे सर्वधर्माणां धर्मोऽधिगतमो मतः यद्भक्त्या पुण्डरीकाक्षं समयजत्यजगत्सदा परमं यो महत्तेज परमं यो महत्तपः परमं यो महद्ब्रह्म परमं या परायणम् पवित्राणां पवित्रं यो मङ्गलानां च मङ्गलम् दैवतं देवतानां च भूतानां यो यत्कदा यतः सर्वाणि भूतानि भवन्त्यादियुगागमे यस्मिन् च प्रलयं याति पुनरेवैव क्षये अस्य लोकप्रधानस्य जगन्नाथस्य भूपते विष्णो नाम सहस्रं मे शृणुमापयामहम् यानि नामानि गौणानि विद्यादानि महात्मनः ऋषिभिः परिगीतानि तानि वक्ष्यामि भूतये ऋषिर्नाम्नां सहस्रस्य वेदव्यासो महामुनिः चन्द्रोऽनुष्ठः सदा देवो भगवान् देवकीसुतः अमृतां शुक्लभो बीजं शक्तिर्देवकीनन्दनः त्रिसामासुरेव तस्य साङ्गदेवी युज्यते विष्णुं जिष्णुं महाविष्णुं प्रभविष्णुं महेश्वरम् अनेकरूपदैत्यान्तं नमामि पुरुषोत्तमम् अस्य श्रीविष्णोर्दिव्यसहस्रनाम स्तोत्रमहामन्त्रस्य वेदव्यासो भगवान् ऋषिः अनुष्टुप्छन्दः श्रीमहाविष्णु परमात्मा श्रीमन्नारायणो देवता अमृतां शुक्लभो पानुलेति बीजम् देवकीनन्दनस्य श्रीशक्तिः उत्तभक्षो मनो देव इति परमो मन्त्रः शङ्खवृणन्दकी चक्रीति कीलकम् नाङ्गदन्तागदातरैत्यस्त्रम् तदान्तपाणिरक्षोभ्यैति नेत्रम् सामेति कवचम् आनन्दं परब्रह्मेति योनिः ऋतुसुदर्शनकाल इति दिग्बन्धः श्रीविश्वरूप इति ध्यानम् श्रीमहाविष्णुरीत्यर्थे ऐश्वर्यरूपे सहस्रनाम जपे विनियोगः ध्यानम् श्रीलोकन्धप्रदेशेषु च मणिविलसे सैकते मौक्तिकानाम् रुद्रैरभ्रैरदभ्रैरुपरिविरचितैः मुक्तपीयूषवर्षैः रूपादौ यस्य नाभिर्व्यदसुरनरचन्द्रसौर्यौ च नेत्रे तत्तस्तं यस्व विश्वं सुरनरकगो भोगिगन्धर्वदैत्यैः ॐ नमो भगवते वासुदेवाय विश्वाकारं गगनसदृशं मेघवर्णं शुभाङ्गम् वन्दे विष्णुं वामयहरं सर्वलोकैकनाथम् पुण्योपेतं पुण्डरीकायदास्तं विष्णुं वन्दे सर्वलोकैकनाथम् महारवक्षस्थलशोभि कौसुमन्नमामि विष्णुं शिरसा चतुर्भुजम् आसीनमम्बुदश्याममायदाक्षमलङ्कृतम् रुक्मिणी सत्यभामाभ्यां सहितं कृष्णमाश्रये विष्णुं विष्णुर्वषट्कारो भूतभव्यभवत्प्रभुः भूतात्मा परमात्मा च मुक्तानां परमागतिः योगो योगविदान्तेका प्रधानपुरुषेश्वरः सर्वशिवस्थाणुर्भूतादिर्निरव्ययः स्वयं पुरादित्यो पुष्कराक्षो महास्वनः
अप्रमेयो ऋषिकेशो पद्मनाभामरप्रभुः अग्राहेश्वाकृतकृष्णो लोहिताक्षप्रदर्शनः ईशानप्राणदप्राणो ज्येष्ठश्रेष्ठप्रजापतिः ईश्वरो विक्रमीतन्वी विक्रमक्रमः शर्मणं शर्मा विश्वरेता प्रजापवः सर्वेश्वर सिद्धा सिद्धि सर्वाधिरच्युतः असुरवसुमना सत्या समात्मा संवितस्तमः रुद्रो बहुशिरा बभ्रविष्णयोनिशिश्रवाः सर्वगः सर्वविद्वानुर्विश्वक्सेनो जनार्दनः लोकाध्यक्षस्तुराध्यक्षो धर्माध्यक्षकृतात्मकः राजश्नुर्भोत्ता सहिष्णुर्जगदादिकः केन्द्रो वामनप्रांशु रमो गोरुतिरोर्जितः तेजो वैद्यः सदा योगी वीरः माधवो मधुः महाबुद्धिर्महावीर्यो महाशक्तिर्महानिधिः श्वासो महाभक्ता श्रीनिवासनितान्गतिः हरिचित्रमनोहंसा सुपत्नो भुजगोत्तमः अमृतोत्सर्वदत्सिंहा सत्तादासक्तिमान् स्थिरः गुरुर्गुरुतमोदामा सत्यसत्यपराक्रमः अग्निग्रामणे श्रीमान् न्यायो नेता समीरणः आवर्तनोति कृतात्मा संप्रतः सम्प्रवर्तनः प्रसादा प्रसन्नात्मा विश्वविद्रुपुः असंज्ञेयो प्रमेयात्मा विशिष्टशिष्टकृतिः विषाहे वृषभो विष्णुर्विषभर्मा वृषोदरः कुजो दुर्गरो वाङ्गे महेन्द्रो वसुतो वधुः तेजस्तेजो विदः प्रकाशात्मा भगवान् श्रीकृष्णेश्वरः भूतभव्यमभन्नादा पवनः पावनो नरः युवादिग्नो युवापट्टो नैकमायो महाशनः कृष्णो विशिष्टसिद्धेश्वरः शिखण्डीनहुषो वृषः अच्युतप्रैतप्राणो प्राणतो वासपानुगः स्कन्दस्कन्दधरो तुर्यो भरतो वायुवाहनः अशोभस्तारणस्तारा शूरशौरिर्गणेश्वरः पद्मनाभो रविन्द्राक्षा पद्मगर्भशरीरकृतो भोगी महासमयज्ञो हविर्हरिः अक्षरो रोहितो मार्गो हेतुर्दामोदरः सः शुद्धपक्षो मनोदेवा श्रीगर्भपरमेश्वरः व्यवसायो विवस्तान संस्थानस्थानतो ध्रुवः रामो विरामो विरजो मार्गो नियो नयो नयः वैकुण्ठपुरुषप्राण प्राणदप्रणवप्रदः ऋतुसुदर्शनकालपरमेष्टिपरिग्रहः विस्तारस्तावरस्तानो प्रमाणज्ञेयम्
अनिर्विघ्नस्तपिष्टो भूतत्मयूपो महामकः यज्ञयुक्तो महेजक्का मधुस्सप्रदाङ्गतिः सुकृतस्वपदस्तोत्मा सुबोधस्वपदस्वृत पापनास्मै शोभ्यापि नैकात्मानैककर्मकृत कर्मदुर्धर्मे सदक्षरमहक्षरम् तमस्मिने सत्त्वस्वा सिंहो भूतमहेश्वरः उत्तरोर्गो मधिर्गोप्रा ज्ञानकव्यपुरातनः सोमा पुरुषोत्तमः देवो विनितस्साक्षी मुकुन्दो मितविक्रमः जो महार्वस्वाभाव्यो जितामित्रप्रमोदनः महर्षिकपिलाचार्यः कृतज्ञो वेदधिपतिः महावराहो गोविन्दा सुषेणकनकाङ्कदी कृष्णोत्तरसङ्कर्षणोच्युतः भगवान्वतहानन्ति वनमाली हलायुधः सुगन्धाकण्ठपरशोत्तारिणोत्रविदप्रदः निजामस्तामवस्तामा निर्वाणं केशजं किशक कुमुदकुमुलेशयः निवर्तेतु कृतात्मा संख्यप्रत्ययमकृत्युवः श्रीधश्रीशश्रीनिवासा श्रीनिधिश्रीपवामनः सत्यस्मद्वशतानन्दो निर्ज्योतिगणेश्वरः उदीर्मा सर्वदक्षक्षो ननीशशाश्वतस्थिरः अग्निष्मानद्वितप्पो विशुद्धात्मा विशोदनः कालनेमिनिहावीरः शौर्यजनेश्वरः कामदेवा काममाना कामे काककृदातमः ब्रह्मण्यो ब्रह्मगुरुब्रह्मा ब्रह्मा ब्रह्मविवर्तनः महाप्रभो महाकर्मा महातेजो महोरगः काव्यस्तव प्रियस्तोत्रं स्तुतिस्तोत्रामणप्रियः मनोजवास्तीर्थकरो वसुदेवा वसुप्रदः सप्तति सत्पुति सत्रा सद्भूति सत्परायणः भूतावासो वासुदेवो सर्वासुदेवोन्नः विष्णुमूर्तिर्महामूर्ति दीप्तमूर्तिर्मूर्तिमान् एकमेकस्य भक्तिव्यात्मत्पदमनुत्तमम् सुवर्णवर्णो हेमाङ्गो वराङ्गश्चन्द्राङ्गदी हेमानदो मान्या लोकस्वामिद्रो भद्रत तेजो वृषद्विरः सर्वशस्त्रमृगाम्बरः चतुर्मूर्ते चतुर्बाहु चतुर्व्यूह चतुर्गतिः समावर्तो निवृतात्मा दुर्जयो दुर्विक्रमः लोकस्वानकस्फुटस्फुटवर्धनः वस्तुतो रत्नामस्वरोचनः सुवर्णबिन्दुरक्षोज्ञ सर्वभागेश्वरेश्वरः कुमुदकुन्दरकुन्दा प्रत्यञ्जपामनोनिलः कुलवस्सुकृतसिद्धा शत्रुहित्रकृदामनः सहस्रार्ति सप्ततिर्मा सप्तैधा सप्तवानः
बृहत्पुरुषस्थूलो पुनर्पुण्यर्गुणो महा तारावृत्तैको योगी योगी शतर्वकामदः तरुणतरो धनुर्वेदो दण्डो दमयितातमः आत्मवाक्सात्मिकस्तत्या सत्यधर्मपरायणः गुहाहेसवितर्ज्योति सुरतिर्विदविभुः अनन्तभूतमुद्भोक्ता सुखदोनैकदोत्रगः सनातनतमः कपिलभ्यः परब्रह्मण्डले चक्रे विक्रमोर्जितशासनः अक्रोरवेशलो दक्षो दक्षिणचक्रान्तरः उत्तारणो दृष्पतिः पुण्यो दुःस्वप्ननाशनः अनन्तरूपो अनन्तश्रीहितबन्धुर्मयामः नाभिपूर्वो लक्ष्मी सुखिरो रुजुराङ्गतः आधारनिलयोदाता पुष्पहासा प्रजातनः प्रमाणं प्राणनिलयं प्राणपुत्राणजीवनः पूर्वस्वभस्वरुस्तारा सवितप्रविदामः यज्ञभृत्यज्ञ यज्ञभुत्यज्ञसाधनः आत्मयोनि स्वयं जातो वैकानस्तामगायनः चक्रे नाथधर्मादधातरः चक्रे नाथधर्मादधातरः सर्वप्रहरणाय तमो नमः इति नारायणो विष्णुर्वासुदेव विरक्षतु नारायणो विष्णुर्वासुदेव विरक्षतु नाम्नां सहस्रं विद्वानामशेषेण प्रकीर्त्यते आसुजं प्राप्यात्मिक सौमुद्रेह च मानवः ऐशोधन समृद्धस्य शूद्रस्वप्नमवाप्यात् कामानवाप्यात् कामे प्रजाद्विकाप्यात् प्रजः सहस्रं वासुदेवस्य नाममेतत् प्रकीर्तये अचलं श्रियमाप्नोति श्रेयप्राप्नोतमोत्तमम् भवद्गर्वो दुरिमान् बलरूपगुणान्वितः भयान्मुच्येत धीतस्तु मुच्येदापन्न आपदः सुवर्णाम सहस्रेण नित्यं भक्तिसमन्वितः सर्वकामविशूदात्मा याति ब्रह्मसनातनम् जन्ममृत्युजरापादि भयं नैवोपजायते युज्येतात्मा सुरक्षान्ति स्त्रीकृतिस्मृतिकीर्तिभिः भवन्तिकृतपुण्यानां भक्तानां पुरुषोत्तमे वासुदेवस्य वीर्येण विद्रुतात्महात्मनः जगत्पदे वर्ततेदं कृष्णसचराचरम् वासुदेवात्महत्याहो क्षेत्रं क्षेत्रज्ञ एव च आचार प्रभुः धर्मस्य प्रभुरच्यतः जङ्गमञ्चेदं जगन्नारायणोद्भवम् वेदाशास्त्राणि विज्ञानम् एतत् सर्वं जनार्दनात् लोकान् व्याप्य भूतात्मा भुङ्क्ते विश्वभुगप्रियः अट्येदिस्तं पुरुषं श्रेय प्राप्तुं सुखानि च
जगतं प्रभुमव्ययम् भजन्ति ये पुष्कराञ्चं न ते यान्ति पराभवम् न ते यान्ति पराभवो नमः इति अर्जुनोवाच पद्मपत्रविशालाक्ष पद्मनाभसुरोत्तमा रत्नानां भ्राता भवजनार्दन श्रीभगवानुवाच मां नाम सहस्रेण सोऽधिष्ठति माण्डवा सोऽनेकेन शोकेन सुरेव संशयः उपैव न संशयो नम इति व्यास उवाच वासनान् वासुदेवस्य वासितन्ते जगत्त्रयम् सर्वभूतनिवासोऽसि वासुदेव नमोऽस्तुते वासुदेव नमोऽस्तु ॐ नम इति माधव्योवाच तेनोपायेन नगना विष्णोर्नाम सहस्रकम् पठ्यते पठितैः नित्यं श्रोतुमिच्छाम्यहं प्रभो ईश्वरोवाच श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं रामनाम वरानने श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं रामनाम वरानने श्रीराम राम वरानने ओं नमः इति ब्रह्मोवाच नमो समन्ताय सहस्रमूर्तये सहस्रपादाक्षि शिरोरुबाहवे सहस्रनाम्ने पुरुषाय शाश्वते सहस्रकोटिवतारिणे नमः सहस्रकोटियुगधारिणे नमो ओं नमः इति संजय उवाच यत्र योगेश्वर कृष्णो यत्र पार्थो धनुर्धरः तत्र श्रीवियोगोतिर्ध्रुवाणीतिर्मतिर्मम श्रीभगवानुवाच अनन्या चिन्तयतो मां ये जना पर्युपासते तेषां नित्याभियुक्तानां योगक्षेममाह्यहम् परित्राणाय साधूनां विनाशाय दुष्पदाम् धर्मसंस्थापनार्थाय सम्भवामि युगे युगे अर्थाभिषण्णाः शिथिलाः सविताः घोरेषु कब्जादीषु वर्तमानाः संकीर्तनारायण शब्दमात्रं विमुक्तदुःखास्मिनो भवन्तु अर्थाभिषण्णाः शिथिलाः सविताः घोरेषु कब्जादीषु वर्तमानाः संकीर्तनारायण शब्दमात्रं विमुक्तदुःखास्मिनो भवन्तु तदक्षरं पदभ्रष्टं मात्राहीनं कियद्भवेत् तत्सर्वं क्षम्यतामेव नारायण नमोऽस्तुते कायेन वाचा मनसेन्द्रिया वा बुद्धात्मना वा प्रकृते स्वभावात् करोमि यद्यत् सकलं परस्मै नारायणायेति समर्पयामि श्रीमन्नारायणायेति समर्पयामि सर्वं श्रीकृष्णार्पणमस्तु जय श्रीमन्नारायण
विष्णोर्यत्परमं पदं पर्याप्य अनन्तरायाय सर्वस्तोमोदिरात्रवत्तमर्वपति सर्वस्यापि सर्वस्वरिचे सर्वमेव त्रिणाप्नोति सर्वं चेति नारायणाय विद्महे वासुदेवाय धीमहि तन्नो श्रीनिवासं प्रचोदयात् तन्नो धरा प्रचोदयात् तन्नो नीला प्रचोदयात् तन्नो रामचंद्र प्रचोदयात् तन्नो सीता प्रचोदयात् तन्नो लक्ष्मण प्रचोदयात् तन्नो हनुमत् प्रचोदयात् तन्नो गरुड प्रचोदयात् तन्नो शेष प्रचोदयात् तन्नो यज्ञराज प्रचोदयात् Aitharai Siddham Silvare Vandane Sevitu Vanavatamare Yaya Bosum Bharulelai Vekamai Tvanapala Kalviratu Nikude Valekale Kulavan Bhotadu Vitai Mare Kulavan Nandivan Govinda Vete Kumne Vete Kum Unanamoduttame Avamurane Amadeyo Mate Anta Mangal Mate Lodavai Ekam Silvare Vandane Sevitu Vanavatamare Yaya Bosum Bharulelai Vekamai Tvanapala Kalviratu Nikude Valekale Kulavan Bhotadu அங்கல்வரை கொண்டவாரை அணிமுதுவரை பக்கரகிறான் போதை சொன்னான் அங்கமரை கொண்டவாரை அணிமுதுவரை பக்கரகிறான் போதை சொன்னான் ఇరవై నాలుగవ పాఠం తీసుకోండి చేతిలో పట్టుకోవాలి ఓకే
வைத்தருளாய் அன்று வளாய் போற்றி கட்டங்கள் கட்டங்கள் கட்டாய் போற்றி ஒன்றாய் போற்றி அன்புடையாய் கடல் போற்றி ஒன்றுடையாய் குணம் போற்றி வெண்ணுவதை கழுவும் போற்றி என்னென்னும் சேவனை ஏற்றுவரை கொள்வார் இன்றியாம் வந்தோர் எழுந்தேரோர் எம்பாவாய் அன்று போற்றி அன்றுபடியாய் பலம் போற்றி ஒன்றுபடியாய் குணம் போற்றி வெண்பனை கடப்பம் போற்றி என்னென்னும் சேவனை ஏற்றுவரை கொள்வாம் இன்றியாமத்தோர் எழுந்தேரோர் எம்பாவாய் ஆண்டே விஸ்வம்பராம் கோலாம் வந்தே ஸ்ரீரங்கநாயகி பர்வதே பூர்ணகோலாம் துளசி தானோதரா ஆண்டே விஸ்வம்பராம் கோலாம் வந்தே ஸ்ரீரங்கநாயகி கோமந்திர சர்வபுரோவிதங்காயோ சோதிமணி மாடும் கொண்டுவோ நீயா நலமத்தவாழமோ நாமரை கழுவுமோ விழுப்பத்தோ வேலத்தோ श्रीमन्नारायण नारायण हरे हरे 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 श्रीमन्नारायण